ऐसे स्तोत्र फलित इच्छा प्राप्ति के स्रोत है। पूर्व जन्म के पवित्र कर्मों के सक्रिय हो जाने पर भाग्य ऐसे स्तोत्रों तक मनुष्य को पहुंचाता है। जय श्री राधा कृष्ण। श्री हेरंब स्तुति भगवान गणेश को समर्पित नर नारायण द्वारा रचित एक चमत्कारी स्तुति है। इस स्तुति का वर्णन मुद्गल महापुराण के तृतीय खंड में मिलता है। इस स्तुति के प्रभाव से व्यक्ति जीवन में भोग और मोक्ष दोनों ही प्राप्त कर सकता है। मनोकामना सिद्धि का यह स्तोत्र एक बेहतरीन मार्ग है। इस स्तोत्र की फलश्रुति में भगवान गणेश द्वारा वर्णन है कि व्यक्ति इस स्तोत्र के माध्यम से जो चाहेगा प्राप्त कर लेगा। महान सफलता एवं तीव्र गणेश भक्ति प्राप्ति कराने वाला यह स्तोत्र एक दिव्य रत्न की तरह है। ऐसे ही गुप्त और रहस्यमय स्तोत्र स्तुतियाँ हम आपके लिए लेकर आते रहते हैं, इसीलिए इस चैनल को सब्सक्राइब अवश्य कीजिएगा। वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में गणपतये नमः कमेंट करना न भूलें। आइए सुनते हैं श्री नरनारायण कृत श्री हेरंब स्तुति। ओम मत श्री नरनारायण कृता श्री हेरंब स्तुतिः। नरनारायणावूचतुः नमस्ते गणनाथाय भक्त संरक्षकाय ते भक्तेभ्यो भक्तिदात्रे वै हेरंबाय नमो नमः। अनाथानां विशेषेण नाथाय गजवक्त्रिणे चतुर्बाहुधरायैव लंबोदर नमोऽस्तु ते। ढुण्डये सर्वसाराय नानाभेदप्रचारिणे भेदहीनाय देवाय नमश्चिन्तामणे नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिस्वरूपिणे योगाय योगनाथाय शूर्पकर्णाय ते नमः। सगुणाय नमस्तुभ्यं निर्गुणाय परात्मने सर्वपूज्याय सर्वाय देवदेवाय ते नमः। ब्रह्मणां ब्रह्मणे तुभ्यं सदा शान्तिप्रदायक सुखशान्तिधरायैव नाभिशेषाय ते नमः। पूर्णाय पूर्णनाथाय पूर्णानन्दाय ते नमः। योगमाया प्रचालाय खेलकाय नमो नमः। अनादये नमस्तुभ्य मादिमध्यान्तमूर्तये सृष्ट्रे पात्रे च संहर्त्रे सिंहवाहाय ते नमः। गताभिमानिनां नाथस्त्वमेवात्र न संजयः तेन हेरम्ब नामासि विनायक नमोऽस्तु ते। किं स्तुवस्त्वां गणाधीश योगाभेदमयं परम् अतस्त्वां प्रणमावो वै तेन तुष्टो भव प्रभो। एवमुक्त्वा नतौ तत्र नरनारायणावृषी तावुत्थाप्य गणेशान उवाच घननिस्वनः। हेरम्ब उवाच वरं चित्तेप्सितं दास्यामि ब्रूतं भक्तियन्त्रितः। महाभागावादिमुनि योगमार्गप्रकाशकौ भवत्कृतमिदं स्तोत्रं मम प्रीतिकरं भवेत्। पठते शृण्वते चैव भुक्तिमुक्तिप्रदं तथा यद्यदिच्छति तत्तद्वै दास्यामि स्तोत्रपाठतः। मम भक्तिप्रदं चैव भविष्यति सुसिद्धिदम्। ॐ इति श्रीमन्मुद्गले महापुराणे तृतीये खण्डे नरनारायणकृता श्री हेरम्ब स्तुतिः सम्पूर्णम्।